उक्तान्येतान् नामानि महात्मनः विश्वेश्वरीं जगद्धात्रीं तिथि संवारकारिणीं निद्रां भगवतीं विष्णु रतिरां तेजसप्रये। ब्रह्मोवाच। त्वं स्वाहा, त्वं सुरा, त्वं ह्रीं संतानस्वात्मा। प्रथमं शैलपुत्री च शैलपुत्र्यै नमो नमः। गन्धं समर्पयामि, अक्षतां समर्पयामि, प्रार्थनापुरस्कारं समर्पयामि। शैलपुत्री माता की जय। द्वितीयं ब्रह्मचारिणी, ब्रह्मचारिणी नमो नमः। गन्धं समर्पयामि, अक्षतां समर्पयामि, प्राप्तस्थानं समर्पयामि। ब्रह्मचारिणी माता की जय। तृतीयं चन्द्रघण्टेति, चन्द्रघण्टे नमो नमः। गन्धं समर्पयामि, अक्षतानि समर्पयामि, प्राप्तिष्पाणि समर्पयामि। स्कन्दमाताय नमो नमः। गन्धम् अक्षतानं प्राप्तिष्पाणिं समर्पयामि। ॐ विश्वेश्वरीं जगद्धात्री संहारकारिणीं निद्रां भगवतीं विष्णु ऋतूनां तेजसप्रभे। ब्रह्मोवाच। त्वं स्वाहा, त्वं सदा, त्वमेव स्तारस्वत्मा सुधा त्वं क्षरे चेत् स्थिता अर्धमात्रा स्थिता नित्या ज्ञानकार्या विशेषतः। त्वमेव सन्ध्या सावित्री, त्वं देवी जननी परा। त्वयेतद्धार्यते विश्वं, त्वयेतत् सृज्यते जगत्, त्वयेतत् पाल्यते देवी, त्वमेव सन्ते सर्वदा।